परस्पर भ्रातरो भगिनी च अस्माकं देशः प्राणेभ्यो अपि प्रियतर अस्य समृद्धौ विविध संस्कृतौ वयं गौरवम् अनुभवामः वयं अस्य सुयोग्या अधिकारिणो भवितु सदा प्रयत्नं करिष्यामः वयं स्वमातापितरौ शिक्षकाणां गुरुजनां च सदैव सम्मानं करिष्यामः सर्वे च सह शिष्टतया व्यवहार करिष्यामः वयं स्वदेश देशवासिनं च प्रति विश्वासार्थ भवेम वयं स्वदेश देशवासिनं च प्रति सत्कृतया वर्तितु प्रतिज्ञा कुर्मः देशा कल्याणे समृद्धौ च अस्माकं सुखं निहितम् अस्ति जयतु भारतम्।